अथ निरञ्जनाष्टकस्तोत्रम्। स्थानं न मानं न च नादबिन्दु रूपं न रेखा न च धातुवर्णं द्रष्टा न दृश्यं श्रवणं न श्राव्यं तस्मै नमो ब्रह्म निरञ्जनाय। वृक्षो न नूलं न च बीजकूलं शाखा न पत्रं न च वल्लिपल्लवं पुष्पं न गन्धो न फलं न छाया तस्मै नमो ब्रह्म निरञ्जनाय। वेदो न शास्त्रं न च शौचसन्ध्ये मन्त्रो न जाप्यं न च ध्यानध्येयं होमो न यज्ञो न च देवपूजा तस्मै नमो ब्रह्म निरञ्जनाय। अधो न चोर्धं न शिवो न शक्तिः पुमान् न नारी न च लिङ्गमूर्तिः ब्रह्मा न विष्णोर्न च देवरुद्रस्तस्मै नमो ब्रह्म निरञ्जनाय। आखाडखाडं न च दाण्डदण्ड्यं कालोऽपि जीवो न गुरु न शिष्यः ग्रहा न तारा न च मेघमाला तस्मै नमो ब्रह्म निरञ्जनाय। श्वेतं न पीतं च रक्तरेतो हैमं न रौप्यं न च वर्णवर्णं चन्द्रार्कवह्ने हृदयो न चास्तं तस्मै नमो ब्रह्म निरञ्जनाय। स्वर्गे न मर्ते न गणे न सत्रे जातेरतीतं न च भेदभिन्नं नाहं न तत्त्वं न पृथक् पृथक्त्वात् तस्मै नमो ब्रह्म निरञ्जनाय। गम्भीरधीरं न घनं न शून्यं संसारसारं न च पापपुण्यं व्यक्तं न चाव्यक्तमभेदभिन्नं तस्मै नमो ब्रह्म निरञ्जनाय। तस्मै नमो ब्रह्म निरञ्जनाय। तस्मै नमो ब्रह्म निरञ्जनाय। इति निरञ्जनाष्टकं सम्पूर्णम्।